श्रीरामो रामभद्रश्च रामचन्द्रश्च शाश्वतः राजीवलोचनः श्रीमान् राजेन्द्रो रघुपुङ्गवः जानकीवल्लभो जैत्रो जितामित्रो जनार्दनः विश्वामित्रप्रियो दान्तः शरणत्राणतत्परः वालिप्रमथनो वाग्मी सत्यवाक् सत्यविक्रमः सत्यव्रतो व्रतधरः सदा हनुमदाश्रितः कौसलेयः करध्वंसी विराधवदपण्डितः विभीषणपरित्राता हरकोदण्डकण्डनः सप्ततालप्रभेत्ता च दशग्रीवशिरोहरः जामदग्न्यं महादर्पा दलनस्ताटकान्तकः वेदान्तसारो वेदात्मा भवरोगस्य भेषजम् दूषणत्रिशिरोहन्ता त्रिमूर्तिस्त्रिगुणात्मकः त्रिविक्रमस्त्रिलोकात्मा पुण्यचारित्रकीर्तनः त्रिलोकरक्षको दन्वी दण्डकारण्यकर्तनः अहल्यशापाशमनः पितृभक्तो वरप्रदः जितेन्द्रियो जितक्रोधो जितामित्रो जगद्गुरुः वृक्षवानरसङ्घाती चित्रकूटसमाश्रयः जयन्तत्राणवरदः सुमित्रापुत्रसेवितः सर्वदेवादिदेवश्च मृतवानरजीवनः मायामारीचहन्ता च महादेवो महाभुजः सर्वदेवस्तुतः सौम्यो ब्रह्मण्यो मुनिसंस्तुतः महायोगी महोदारः सुग्रीवेक्षितराज्यदः सर्वपुण्यादिकफलः स्मृतसर्वाघनाशनः आदिपुरुषः परमपुरुषो महापुरुष एव च पुण्योदयोदयासारः पुराणपुरुषोत्तमः स्मितवक्तो मितभाषी पूर्वभाषी च राघवः अनन्तगुणगम्भीरो धीरोदात्तगुणोत्तमः मायामानुषचारित्रो महादेवादिपूजितः सेतुकृज्जितवाराशिः सर्वतीर्थमयो हरिः श्यामाङ्गः सुन्दरः शूरः पीतवासादनुर्धरः सर्वयज्ञदिपो यज्वा जरामरणवर्जितः विभीषणप्रतिष्ठाता सर्वावगुणवर्जितः परमात्मा परं ब्रह्म सच्चिदानन्दविग्रह परं ज्योति परं धाम पराकाशः परात्परः परेशं पारगः पारः सर्वदेवात्मकः परः श्रीरामाष्टोत्तरशतं भवतापनिवारकं सम्पत्करं त्रिसन्ध्यानो पठतां भक्तिपूर्वकं रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीताया पतये नमः इति श्रीरामाष्टोत्तरनामस्तोत्रम्।